महाभागं सावर्णे स्तरयोरवे सरोचीशन्तरे पूर्वं चैत्रवंशा समुद्भवः सुरातो नमराजाभूत् समास्ते कृतिमण्डले तस्या वरदा सम्यक् प्रजापुत्रो निपूरसाम् अभूवत्सत्रवो भूपा पूरविध्वंसिनस्तदा तस्यातैरवद्युध्यां मते प्राबलदण्डिनः नन्नैरवशतिर्युद्धे कोलविध्वंसिभिर्जितः तदा स प्रमायातु निजोद्देशदीपो भवात् आक्रान्तस्य महाभागस्तैस्तदा प्रबलार्भिः अमार्तैबलिर्भिर्दो दुर्बलस्यादुरन्मभे कोशाबलं च परेदं तत्रा विश्वापुरे ददः ततो मृगयवर्जेन हृदा सम्यस्सभूवते एकाकी हयमार्ज्य जगामग्रहणवनं स तत्र क्षममद्राक्षेत् बीजमध्यस्समेधसः उपसन्तस्य पदाकिरणं मुनिशिशूरसुहृदं तस्थौ किञ्चित् सकालं च मुनेनातेन सत्कृतम् ईदस्य तस्याविचरन् तस्मिन् मुनिरवश्रमे सुचिन्तयस्तदास्तत्र ममत्वाकृष्टचेतना मत्पूर्वै फलितं पूर्वं मया हीनं पुरं हेदात् माधवित्तै तेरसदिवृत्तै धर्मतः पल्लवे नमः न जाने सबदानो मे सुराहस्ति सदा मदः मम वैरिवसमजातं कानभोगानुलप्सते जे ममानुगतं नित्यं प्रसादधनभोजन हि अनोवृत्तिं ध्रुवन्त्यद्य कुर्वन्तन्नमहेभिदाम् असम्यगवशीलस्ते कुर्वद्भिशतमयं सञ्जीदस्य दुःखेन खाङ्कोशगमिष्यते ॐ विष्णुं शिवाय संप्रदानाय भगवती गंगादेव मम वैरिवसंजातः कानभोगानुलप्सते जे ममानुगतं नित्यं प्रसादधनभोजन हि अनोवृत्तिं ध्रुवन्त्य कुर्वन्तन्नमहेभिदाम् असम्यगवशीलस्ते कुर्वद्भिशतमयं सञ्जीदस्य दुःखेन खाङ्कोशगमिष्यते एतस्यास्य सदं चिन्त्यापार्थवर्धिवम् ओम नमो सद्यो मं कर्मं गंगा अयत्रे भगवती गंगा देवी नमः ओम विष्णु शुभायं समवदु तत्रा विप्रासमाभ्यासे वैषम्येकं ददर्शजः सा पृष्ठस्तनगस्तरुभो हेतुस्यागमनेत्रकाः सशोकायुगस्मात्वं दुर्मणायैव लक्ष्यसे इत्याकर्णवतस्तस्य भूपदे प्रणोदितां प्रत्तो वसतं वैश्य वसतो भगवती गंगा